अग्निमीळे पुरोहितं यज्ञस्य देवमृत्विजम् होतारं रत्नधातमम् ऋग्वेदात्मने सूर्यनारायणस्वामिने नमः। इषेत्वोर्जे त्वा वायवस्थोपायवस्थदेवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे। यजुर्वेदात्मने सूर्यनारायणस्वामिने नमः। अग्न आयाहि वीतये गृणानो हव्यदातये निहोता सत्सि बर्हिषि। सामवेदात्मने सूर्यनारायणस्वामिने नमः। षण्णो देवीरभिष्टय आपो भवन्तु पीतये शय्योरभिस्रवन्तु नः। अथर्ववेदात्मने सूर्यनारायणस्वामिने नमः। गृणिः सूर्य आदित्यो न प्रभावात्यक्षरम् मधुक्षरन्ति तद्रसम् सत्यं वै तद्रसमापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः सुवरो। छायासु वर्चलाम्बा समेत श्रीसूर्यनारायणस्वामिने नमः। तरणिर्विश्वदर्शतो ज्योतिष्कृदसि सूर्या विश्वमाभासि रोचनम् उपयाम गृहीतोऽसि सूर्याय त्वा भ्राजस्वत एष ते योनिः सूर्याय त्वा भ्राजस्वते। छायासु वर्चलाम्बा समेत श्री सूर्यनारायणस्वामिने नमः। ॐ ह्रां उद्यन्नद्यमित्रमहः मित्राय नमः। ॐ ह्रीं आरोहन्नुत्तरान्दिवम् रवये नमः। ॐ ह्रूं रुद्रोगं मम सूर्याय नमः। ॐ ह्रैं हरिमाणञ्च नाशया भानवे नमः। ॐ ह्रौं शुकेषु मे हरिमाणम् खगाय नमः। ॐ ह्रः रोपणाकासु दध्मसि पूष्णे नमः। ॐ ह्रां अथो हारिद्रवेषु मे हिरण्यगर्भाय नमः। ॐ ह्रीं हरिमाणन्निदध्मसि मरीचये नमः। ॐ ह्रूं उदगादयमादित्यः आदित्याय नमः। ॐ ह्रैं विश्वेन सहसा सह सवित्रे नमः। ॐ ह्रौं विशन्तं मम रन्धयन् अर्काय नमः। ॐ ह्रः मो अहं द्विषतो रथं भास्कराय नमः। ॐ ह्रां ह्रीं उद्यन्नद्यमित्रमहः आरोहन्नुत्तरान्दिवम् मित्ररविभ्यां नमः। ॐ ह्रूं ह्रैं रुद्रोगं मम सूर्या हरिमाणञ्च नाशया सूर्यभानुभ्यां नमः। ॐ ह्रौं ह्रः शुकेषु मे हरिमाणम्
रोपणाकासु दध्मसि खगपूषभ्यां नमः। ॐ ह्रां ह्रीं अथो हारिद्रवेषु मे हरिमाणन्निदध्मसि हिरण्यगर्भमरीचिभ्यां नमः। ॐ ह्रूं ह्रैं उदगादयमादित्यः विश्वेन सहसा सह आदित्यसवितृभ्यां नमः। ॐ ह्रौं ह्रः विशन्तं मम रन्धयन् मो अहं द्विषतो रथम् अर्कभास्कराभ्यां नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं उद्यन्नद्यमित्रमहः आरोहन्नुत्तरान् दिवम् हृद्रोगं मम सूर्या हरिमाणं च नाशय मित्ररविसूर्यभानुभ्यो नमः। ॐ ह्रौं ह्रः ह्रां ह्रीं शुकेषु मे हरिमाणम् रोपणाकासु दध्मसि अथो हारिद्रवेषु मे हरिमाणन्निदध्मसि खगपूषहिरण्यगर्भमरीचिभ्यो नमः। ॐ ह्रूं ह्रैं ह्रौं ह्रः उदगादयमादित्यः विश्वेन सहसा सह विशन्तं मम रन्धयन् मो अहं द्विषतो रथम् आदित्यसवित्रर्कभास्करेभ्यो नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः उद्यन्नद्यमित्रमहः आरोहन्नुत्तरान् दिवम् हृद्रोगं मम सूर्या हरिमाणं च नाशय शुकेषु मे हरिमाणम् रोपणाकासु दध्मसि मित्ररविसूर्यभानुखगपूषभ्यो नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः अथो हारिद्रवेषु मे हरिमाणन्निदध्मसि उदगादयमादित्यः विश्वेन सहसा सह विशन्तं मम रन्धयन् मो अहं द्विषतो रथम् हिरण्यगर्भमरीच्यादित्यसवित्रर्कभास्करेभ्यो नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः उद्यन्नद्यमित्रमहः आरोहन्नुत्तरान् दिवम् हृद्रोगं मम सूर्या हरिमाणं च नाशय शुकेषु मे हरिमाणम् रोपणाकासु दध्मसि अथो हारिद्रवेषु मे हरिमाणन्निदध्मसि उदगादयमादित्यः विश्वेन सहसा सह विशन्तं मम रन्धयन् मो अहं द्विषतो रथम् मित्ररविसूर्यभानुखगपूषहिरण्यगर्भमरीच्यादित्यसवित्रर्कभास्करेभ्यो नमः आदित्यो वा एष एतन्मण्डलं तपति तत्र ऋचस्तदृचा मण्डलगुं सऋचां लोकोऽथय एष एतस्मिन् मण्डलेऽर्चिर्दीप्यते तानि सामानि स साम्नां
लोकोऽथय एष एतस्मिन् मण्डलेऽर्चिषि पुरुषस्तानि यजुगुंसि स यजुषा मण्डलगुं स यजुषाम् लोकस्यैषात्रय्येव विद्या तपति य एषोऽन्तरादित्यै हिरण्मयः पुरुषः छायासु वर्चलाम्बा समेत श्रीसूर्यनारायण स्वामिने नमः आदित्यो वै तेज ओजो बलं यशश्चक्षुश्रोत्रमात्मा मनो मन्युर्मनुर्मृत्युः सत्यो मित्रो वायुराकाश प्राणो लोकपालः किं कं तत्सत्यमन्नममृतो जीवो विश्वः कतमः स्वयंभु ब्रह्मैतदमृत एष पुरुष एष भूतानामधिपतिर्ब्रह्मणः सायुज्यगुं स लोकतामाप्नोत्येतासामेव देवतानागुं सायुज्यगुं सार्ष्टितागुं समानलोकतामाप्नोति य एवं वेदेत्युपनिषत् छायासु वर्चलाम्बा समेत श्रीसूर्यनारायण स्वामिने नमः ॐ शान्तिः शान्तिः शान्तिः